వెల్కమ్ టు ఈ పాఠశాల ఈ పీ పాఠశాల కృతే హార్దం స్వాగతం వ్యాహరా మన నామేయం జె రామకృష్ణ తిరుపతిస్థ రాష్ట్రీయ సంస్కృత విద్యాపీఠాయ వ్యాకరణ విభాగే ఆచార్య అస్మి సంప్రతి నాగేశోపాధ్యాయ ప్రణీత वैयाकरणसिद्धान्तलघुमञ्जूषां समाश्रित्य यत् पञ्चदशं पत्रं वर्तते अस्मिन् पत्रे अपादानसंज्ञाविधायकं वारणार्थानाम् ईप्सितः इति सूत्रं तत्सूत्रम् आश्रित्य विचारः क्रियते अस्य पाठस्य मुख्या अंश सारे यथा प्रस्तावना उपोदघाता प्रकृतूत्र अर्था वाराणा सूत्र से लघुव्याख्यानम वैयाकसीद्धाघुमंजूषारीतिया सूत्राथिचार वारयति इत्यत्र वृद्धातुहु यहां स्थिति तस्य वृद्धातो हो अर्थविचारः एतर सूत्रप्रत्याख्यान अप्रकारः गदाधरे जगदीश उपाद्याययो हो मत निराकरणं

विचारितः आदौ तस्य सूत्रस्य लघुव्याख्यानम् कृतम् अवसरे परा उपसर्गपूर्वकजिधातोः प्रयोगे असोढः अशक्यः अर्थः अपादानसंज्ञः स्यात् इति तदर्थः वर्णितः एवम् असोढः इत्यत्र शः मर्षणे इत्यस्माद्धातोः क्तप्रत्यये कृते सति या प्रक्रिया वर्णनीया आसीत् सा तत्र प्रदर्शिता पराजयते इत्यत्र वस्तुतः जि अभिभवेत धातुः परस्मैपदी अथापि वि पराभ्याम् जेः इति सूत्रानुसारेण आत्मनेपदं भवति इति

प्रकृतसूत्रार्थविचारे अर्थात् वारणार्थानामीप्सि सूत्रार्थविचारे खण्डदेव नागेशयोः ऐकमत्यम् इत्यंशः प्रस्तूयते एवमाद्याः अंशाः अत्र प्रकृतसूत्रार्थविचारे करिष्यन्ते सम्प्रति अस्य पाठस्य उपोद्घातरूपेण

इत्यादिषु वारयति त्रियः व्री धातुः तदर्थः अत्र विचारयिष्यते तदवसरे काश्चन शङ्काः कृताः तासाम् शङ्कानां समाधानानि च प्रोक्तानि ततः परम् अस्य सूत्रस्य वारणार्थानामीप् महाभाष्ये कथं प्रत्याख्यानम् कृतम् इत्यंशः प्रस्तूयते एतत् सूत्रार्थविचारे नैयायिकानां मतं यद्वर्तते आदौ तेषां मतं निरूप्य नागेशोपाध्यायदिश तन्मतस्य निराकरणं क्रियते ततः पाठस्य सारः इत्येवं रीत्या एते अंशाः अस्मिन् पाठे विचारयिष्यन्ते आदौ वारणार्थानामीप्सितः इति सूत्रस्य क्रियते वारणार्थानाम् ईप्सितः अष्टाध्याय्यां प्रथमाध्यायस्य चतुर्थे पादे सप्तविंशतितमम् इदं सूत्रं वारणार्थानामीप्सितः इति वारणार्थानाम् ईप्सितः इति पदविभागः अस्मिन् सूत्रे पदद्वयं वर्तते अत्र सूत्रे कारके इति सूत्रम् अधिक्रियते तथा ध्रुवमपाये अपादानम् इति सूत्रात् अपादानम् इति च पदम् अनुवर्तते एवं स्थिते

వారణ వస్తు వ్యేత వు అర్థసు అలౌకిక విగ్రహవాక్యం ఎనం అలౌకిక విగ్రహవాక్యం ఆశ్రిత్య అనేకమన్యపదా సూత్రేణ బహూరై సమాసూరై సమాసా కొత్త సమాచూ අශ්‍ය සමුදායස්්‍යය නම වාරණ සු අර්ථා සු ඉතියහා සමුදායහ වර්තතේ. අශ්‍ය සමුදායස්්‍යයා, ප්‍රාධිපිතික සම්්‍යා අස්තිෙක්. තේන ප්‍රාධිපිතික සම්්‍යාම ආශ්තරීත්‍ය සුපෝධාතුු ප්‍රාතිපිලිකයෝ හෝ. ඉට්‍යවම් ප්‍රාතිපදිිකාවයවශ්‍ය සුපහා ඉත්‍යුක්ත ප්‍රකෘති උභයෝහෝ සු ඉතිපරථයෝහෝ लुक् क्रीयते तदन वर्थ स्थित सवर्ण दीर्घे जाते वरणा तथा ष्ठी विभक्ति बहुवचनेौजसमोट इत्यादिना सूत्रेण प्रत्यये प्रत्यय कृते वार्व रीत प्रक्रिया सिद्ध्य्री वर्णे धा

इप्सित शब्दः लोके इच्छावाच्य यथा किम तव इप्सितं मम कः तव अभिप्रायः इत्यौमृत्य इप्सित शब्दः लोके अभिप्रायस्य वाचकः व्याकरणशास्त्रे तु ईप्सितै इद शब्दः आप्लु व्याप्तौ इत्यस्माधातोः सन्नंतात कृत् प्रत्यये सति निष्पन्नः ईप्सित शब्दः क्रियावाचकः एतोद किम जातम् ईप्सित शब्दस्य अर्थद्वयं वर्तते अभिप्रायः इत्येकः अर्थः क्रिया इति अपरार्थः प्रकृतेय सूत्रे ईप्सितशब्दस्य द्वितीयः अर्थः एव स्वीक्रियते नाम क्रिया इत्यर्थः तथा च वारणार्थानां धातूनां प्रयोगे ईप्सितः यत् कारकं तत् अपादानसंज्ञं स्यात् इति सूत्रार्थः उदाहरणं यवेभ्यो गां वारयति अत्र वारयति इत्यत्र व्रूञवरणे इति धातुः चुरादिन्यन्तः प्रयुक्तः वा न एतद् वारणार्थकः अयं धातुः वर्तते इति हेतोः ईप्सितः अर्थः कः इत्युक्ते यवाः एतेषाम् यवानाम्

अत्र गौहु अपि इप्सितायैव तद्धि यथा यवानाम इप्सितत्वात् अपादान संज्ञा प्रकृत सूत्रेण बोधीता एवम् स एव धातुं कारणार्थकः धातुः अत्र गोहो अपादानत्वं स्यात् कथं वा कर्मत्वं इति प्रश्नः तत्र उच्यते

ईप्सिततमत्वेन विवक्षणात् कर्मसंज्ञा एव भवति यदा कर्मसंज्ञा तदानीं कर्मणि द्वितीया इति सूत्रेण द्वितीया भक्तिरेव प्रवर्तते इति हेतोः नात्र अपादानत्वं नापि पञ्चमी किन्तु गोः कर्मत्वमेव तेन द्वितीया भक्तिर् कुतः इत्युक्ते गौः ईप्सितमत्वेन विवक्षिता इति हेतोः तस्याः कर्मत्वमेव एवं ध्रुवमपाये अपादानम् इति सूत्रेण वृक्षादीनामेव यवानां कुतः न अपादानता इति शङ्का कृता शङ्कायात् नाम शङ्कायाः मूलं पश्यामः इदं सूत्रं मास्तु इदं सूत्रं किमर्थमुक्तं यवेभ्यो गां वारयति इत्यत्र यवादीनाम् अपादानसंज्ञासाधनार्थम् इदानीं प्रश्नः अस्ति नाम यवानां संयोगः अस्ति गोः तथा इदानीं किं क्रियते वारयति इत्युक्ते तस्मात् संयोगात् विभागः वर्तते तथा च वृक्षात् पर्णं पतति इत्यत्र यथा संयुक्तयोः वृक्षपर्णयोः मध्ये पर्णस्य विभागे जाते सति ध्रुवं यथा वृक्षः तस्य अपादात्त्व उक्तं तद्रीत्या यवसन्निधिः गव ಗವ ತಿಗ ಕ್ರಿತೆ ಪೂರ್ವಸೂತ್ರನುಸಾರೇ ನಮ್ಮ ಧ್ರುವಮಾಯ ಸೂತ್ರೇಣವೇ ಯವಾಂ ಅಪದ ಸಾಧು ಶಕ್ಯತೆ ಖಿಲ ತೂತ್ರ ಕಾ ಆವಶ್ಯಕ ಶಂಕ ಸುಚ್ಯತೆ ಭೋ ಯವಾತ್ ಪ್ರಗೇ ಗಾಂ ವಾರ ಇರಸಿ ಭದ್ರೀತ್ಯ ಯವ ಸಂಗತಿ ತ ವಿಭಾಗ ಚೇತ್ ಪೂರ್ವಸೂತ್ರ ಯವ ಸಂಗಾತ್ ಪ್ರಾಗೇವ ನಮ ಯವಾನ್ ಪ್ರತಿ ಗೌನ ಪ್ರಸಕ್ತ ತ ಪೂರ್ವೇವ ನಮ್ಮ ಕದಚಿತ್ ಇಂಗ ಯವಾನ್ ಪ್ರತಿ ಗಚೇತ್ರಿ ಧಯ ಯವಸಂಗಾ ವಾರಯತಿ ಹೇತ ಸಂಯುಕ್ತ ಚೇತ್ ತತ್ರ ವಿಭಾಗೇ ಪೂರ್ವಸೂತ್ರೇಣ ಸಿದ್ಧಿ ನಮ್ಮ ದ್ರವಪಾಯಸೂತ್ರೇ ಅದುಗಾತ್ ಪ್ರಗೇವೇ ಗೋಹವಾರಣೇತೂತ್ರೇಣಿ ಅಥ ಪ್ರಕೃತಸೂತ್ರೇಣ ವಾರಣಾರ್ಥನೂತ್ರೇಣ ಅಪದನತ ಸಾಧನೀಯ ಹೇತು ఇదం సూత్రం ఆవశ్యకమే తదుపరి క్షేత్రే యవేభ్యోగాయతి ప్రయోగ అత్ర పూర్వముక్త యవాదసంజ్ఞేత్ర అపాదనసా కు

तदभावेपि परत्वात् क्षेत्रस्य अधिकरणतैव तदुपरि शङ्का भोः ईप्सितमिति मास्तु केवलं वारणार्थानां तावदेव भवतु तर्हि यवानाम् अपादानत्वम् इष्टमेव गोः अपि अपादानत्वं प्राप्तं किन्तु तदविवक्षया कर्मत्वेन विवक्षायां द्वितीया भक्तिः भवति

ಕ್ಷೇತ್ರ ಅಧಿಕರಣ ವಿವಕ್ಷ ಕ್ರಿಯೆ ಅಥವಾ ಪರ್ವಾ ಅಧಿಕರಣತಿ ಹೇತು ಈಪ್ಸ್ರೇ ಮಾಸ್ತು ಇಂಕಾ ಆಗುತ್ತ ತಮಾನಮುಚ್ಯತೆ ಭೋದುಕ್ತರೀತ್ಯ ಶೇಷತ್ ವಿವಕ್ಷಾ ಷಷ್ಠಿ ಶೇಷ ಅ षष्ठीविभक्तिः प्राप्नोति अतः तस्याः षष्ठी विभक्तेः सूत्रे ईप्सितम् इति पदम् आवश्यकमेव इत्यनया रीत्या अस्य सूत्रस्य लघुव्याख्यानम् सम्पन्नम् लघुमञ्जूषारीत्या सूत्रार्थविचारः क्रियते यवेभ्यो गाम् वारयति अग्नेः माणवकम् वारयति कूपात् अन्धं वारयति व्यापार अभावानुकूलो व्यापारः धात्वर्थः कुत्र वारयति इत्यत्र यवेभ्यो गां वारयति इत्यत्र वा भवतु अग्नेर्माणवकम् वारयति इत्यत्र वा भवतु कोपादन्धम् वारयति इत्यत्र वा भवतु्यापाराभावानुकूलो व्यापारः धात्वर्थः अभावप्रतियोगिव्यापारजन्यफलाश्रयः अत्र अपादानम् वारणार्थाना इति इति सूत्रा धात्वर्थफलाश्रयत्वम् अत्र ईप्सितत्वं तेन भक्षणसंयोगाद्याश्रयत्वात् यवादीनाम् अपादानत्वम् इति नागेशोपाध्यायस्य पङ्क्तयः सन्ति लघुमञ्जूषाय इदानीम् एतासां पङ्क्तीनाम् अर्थः विव्रियते अत्र

ನಿವರ್ತಯರ್ಗಪೂರಕೃತನೆಸ್ಮಾ ಹೇತುಮತಿ ಸೋತೃಚ್ ಅನ ಪ್ರಕ್ರಿಯ ಪ್ರಾಯ ಸೋತಿ ಇಂ ಯಾಂ ವಾರಯತಿ ಅಗ್ನೆ ಮಾಡವಕ ವಾರಯತಿ ಕೂಪದ್ದಂ ವಾರಯತಿ ತ್ರಯ ಪ್ರಯೋಗ ಪ್ರದರ್ಶಿ ನಾಗೇಶೋಪಾಧ್ಯಾಶಯನ ಅ

भक्षणसंयोगौ आदि यस्य तत् भक्षणसंयोगादि फलमित्यर्थः नाम अत्र द्वन्द्वान्ते श्रूयमाणं पदं प्रत्येकम् अभिसम्बध्यते इति न्यायः तथा च भक्षणम् इति यः अर्थः संयोगः इति यः अर्थः इति तादृशं यत् फलम् तज्जनकः यः व्यापारः इत्युक्ते गवादिनिष्ठः आगमनादिः व्यापारः तदभावानुकूलः व्यापारः इत्युक्ते चैत्रादिनिष्ठः ताडनरूपः व्यापारो वा करशनरूपो व्यापारो वा वारयति इत्युक्ते यवेभ्यो गां वारयति इत्युदाहरणम् आश्रित्य भक्षणम् इत्युक्तं लक् नाम पुरे यः उक्तः തക്ഷണ സംയോദി അത്ര ത്രിഷുദാഹരണേഷു ആദ്യം ഉദാഹരണം യർത്തേത്യേഭ്യോ ഗം വാരത്തത്ര ഭക്ഷണം ഫലം അഗ്നേർ ബാണവകം വാരയതി കൂപദണ്ഡം വാരയതിയോ ഫലം അതപി ഉദാഹരണം വർത്തേ ആദ്യ ഉദാഹരണേ ഭക്ഷണപം ഫലം ദ്വിതീയസ്മൻ തൃതീയസ്മരണേ സംയോ ഇതി ഫലം वारयति इत्यादीनां धातूनाम् अर्थः एव प्रवृत्तिविघातः एतावत् किं जातं यः अर्थः वर्णितः नाम भक्षणसंयोगादिजनकव्यापार अभावानुकूलो व्यापारः व्रूधातोरर्थः इति अस्यैव अर्थस्य प्रवृत्तिविघातः इत्यपि व्यवहारो अस्ति इदानीं शङ्का चैत्रनिष्ठ వ్యాపార అభావ రూప ప్రధానవ్యాపారజన్య అభావళశ్రయన వాక్యం కథం వారేతి సత్యం ఇదనీ చైత్రనిష్ట ప్రధానవ్యాపారుక్ నమ ప్రవృత్తి అభావానుకూలో వ్యాపార

उभय अत्रापि इदम् साधारण्येन वर्तते एवञ्च प्रधानव्यापाराश्रयः एव कर्ता इति न नियमः प्रागुक्तरीत्या गवादेहे अपादानत्वं प्राप्तम् किन्तु तत्र भवदुक्तम् सत्यम् अपादानता प्राप्ता किन्तु ताम बाधित्वा कर्तुरीप्सिततमं कर्म इति सूत्रेण परत्वात् कर्मसंज्ञा

यवादेः अपादानत्वं सिद्ध्यति अत्र किञ्चित् जागृत्या परिशीलनीयं वस्तुतः यवक्षेत्रमेकं वर्तते यवानां क्षेत्रं तस्मिन् क्षेत्रे गौः प्रविष्टः अथवा प्रविष्टा न प्रवेष्टुम् उद्युक्ता इदानीं किं जातं गवि कश्चन व्यापारः वर्तते कोऽसौ व्यापारः इत्युक्ते ప్రసంజనానుకూలో వ్యాపార నమ యవాన్ ఉద్దిశ్య అయ్యి ప్రసంజనానుకూలో వ్యాపారౌ అౌ త మా గతుర్షతి అం తాడయతి అన్య కం జాతం ప్రసజ్యమాన యొక్క ಅಪಾರ ನಮ್ಮ ಯವಸಂಯೋಾನುಕೂಲವ್ಯಾ ತ ಯೋಗನುಕೂಲವರ್ತ ಗೌಸಂಯೋಗಾನುಕೂಲವ್ಯಾಪ ಅಭಾವನುಕೂಲ ವ್ಯಾಪಾರ ಕರ್ತ ದೇದ ಅಯಂ ಬಹುವಾರ ಉಚ್ಯತೆ ದ್ವೌ ವ್ಯಾಪಾರೌ ಕರ್ತ ಕರ್ತ ಯದ ವ್ಯಾಪಾರ द्वौ यदा अवश्यन्ते फले तद्रीत्या अप्रधानगवादिकर्तृनिष्ठव्यापारजन्यफलाश्रयत्वेन यवादेः अपादार्थं सिद्ध्यति प्रधानचैत्रादिकर्तृनिष्ठव्यापारजन्यफलाश्रयत्वेन गवादीनां कर्मत्वं सिध्यति गवादी इत्येवं रीत्या अत्र व्यवस्था क्रियते सूत्रे ईप्सित इति पदेन प्रधानकर्तृरेव आक्षेपः लभ्यते शङ्का तथा च तन्निष्ठव्यापार्जन्यफलाश्रयत्वेन गोः अपादानता कुतो न इति पुनः आक्षेपः भोः भवदुक्तं सत्यम् ईप्सितपदेन कर्ता आक्षिप्यते कर्ता नाम अत्र द्वौ कर्तारौ स्तः किन्तु प्रधानत्वात् ईप्सितपदेन प्रधानकर्तुरेव नाम चैत्रादेरेव आक्षेपः लभ्यते तथा च तन्निष्ठः इत्युक्ते चैत्रादिष्ठः यः व्यापारः तज्जनीयत्फलं तदाश्रयत्वेन गोः अपादानता कुतो न इति शङ्क समाधानमुच्यते भोः उभयत्र भेदं पश्यामः कर्तुरीप्सिततमं कर्म इति सूत्रे ಶಬ್ದ ಈಪ್ಸಬ್ಸ್ ವಾರಣಾರ್ಥ ಶಬ್ದ ಅಸ್ತಿ ಕರ್ಮಸಂಜ್ಞಾಧಕೆ ಸೂತ್ರೇ ತಮಗ್ರಹಣ ಅಸ್ತಿತ ಪ್ರಧಾನವ್ಯಾಪರ್ಜನ್ಯಫಲ್ರಿಯಪ್ಸಂಜ್ಞಾ ಪ್ರಯೋಜಕ ಪ್ರಕೃತಸೂತ್ರೇ ತಮ ಪ್ರತ್ಯ ಪ್ರಕೃತಸೂತ್ರೇ ನಮ್ಮ ವಾರಣರ್ಥ ಸೂತ್ರೆ ತಮ ಪ್ರತ್ಯ ಪ್ರಕರ್ಷಸ ವಿವಕ್ಷ ನಮ ಅತಿ ತಮಭಿಷ್ಠ ಸೂತ್ರೇಣ ಅತಿಶಯಿತೆ ಅರ್ಥ ಪ್ರಕರ್ಷೇ ಅರ್ಥೆ ತಮ ಪ್ರತ್ಯ ಸತ್ಯಯ ಕರ್ಮಸಂಜ್ಞಾ ವಿಧಾಯಕ ಸೂತ್ರ ವರ್ತನೆ ಪ್ರಕೃತೂತ್ರೇ ವಾರಣಾ ಸೂತ್ರಸ್ತಿ ತ अप्रधानव्यापार्जन्यफलाश्रयत्वम् ईप्सितत्वम् अत्र किञ्चित् जावृत्य विलोक्यता प्रधानव्यापार्जन्यफलाश्रयत्वम् ईप्सिततमत्वम् अप्रधानव्यापारजन्यफलाश्रयितम् ईप्सि तत्त्वम् इदमेव अपादानता प्रयोजकम् इति हेतोः अत्र गोः अपादानता कुतो नास्ति इति शङ्कायाः ఏం రీత్యా సమాధానముక్తం ఇదృత పరిశీలయా ఈసితమం పదం ఈ అతిశయేన ఈప్సితం దేవదత్తే మనుష్యత్వం వర్తతే చైత్రే మనుష్యత్వం వర్తతే తర్రీత్యా ఈప్సి ఈ అస్మ వ్యాప్ पक्कः धर्मः अस्ति ईप्सितत्वम् इति तथापि प्रकर्षविवक्षया परत्वात् कर्मसंज्ञा परिशेषात् अप्रधानव्यापार्जन्यफलाश्रयत्वमेव ईप्सितत्वम् तेन गवादिनिष्ठ अप्रधानव्यापार्जन्यफलाश्रयत्वेन यवादेः अपादानत्वं चैत्रादिनिष्ठप्रधानव्यापार्जन्यफलाश्रयत्वेन गवादीनां कर्मत्वम्

यवेभ्यो गाँव वारयति तत्र शब्द बोध सिद्ध्यति एवं स्थिते इदमपि सूत्र महाभाष्ये प्रत्याख्यातम् तत्र भगवता भाष्यकृता पतंजलिना प्रोक्तम् यथा अयमपि योगः शक्यते अवक्तुम् कथं माशेभ्यो गाँव वारयति इति पश्यति अयम् यदि इमाः गावः तत्र गच्छन्ति ध्रुवं सस्यविनाशः सस्यविनाशे अधर्मश्चैव राजभयञ्च सः बुद्ध्या सम्प्राप्य निवर्तयति तत्र ध्रुवपाये अपादानम् इत्येव सिद्धम् इति अत्र भाष्यकाराणाम् आशयः सुस्पष्टः वर्तते अथापि किञ्चित् विवरीतुं प्रयते अयमपि योगः इत्युक्ते पूर्वं यथा भीत्रार्थानां भयहेतुः इति योगः शक्यते अवक्तं तद्वत् अयमपि नाम पराजयरसोडसूत्रं यथा शक्यते अवक्तं तद्वत् वारणार्थनिवसितः इति भोः यदि इदं सूत्रं प्रत्याख्यायते अस्य सूत्रस्य उदाहरणानि सन्ति माशेभ्यो गांवारे इति

भाष्यकाराणाम् इमाः पङ्क्तयः दर्पणायन्ते यदि इमाः गावः तत्र गच्छन्ति नाम माषक्षेत्रं गच्छन्ति चेत् ध्रुवं सस्यविनाशः नाम माषसस्यं यद्वर्तते तस्य सस्यस्य विनाशः भवति सस्यविनाशे सति अधर्मः यतो हि कस्यचन पुरुषस्य यत् क्षेत्रे सस्यं वर्तते तस्य सस्यस्य विनाशः इत्युक्ते अधर्मः तत्तु धर्माय नैव भवति किञ्च न केवलमधर्मः राजभयञ्च तस्य क्षेत्रस्य स्वामी यः भवति सः राज्ञः सकाशे गत्वा निवेदयति अमुकस्य देवदत्तस्य गावः मम क्षेत्रे आगत्य सस्यस्य विनाशं రాజా రాజాత్ ఏనం దండయతి అత అధర్మాతి వర్త రాజభీతి అత మమ అధర్మ మాస్ రాజభయమాప్య తా గవ నివర్తయతి నా यदि इमा गाव त्र गेयु वस्तु गाव न गूर्वे यदि कदाचि गच्छन्ति चेत सस्यानां विनाशः सस्यवनाशे अधर्मः अराजभयञ्च इति बुद्ध्या तत्र प्राप्य ताः गावः निवर्तयति इति हेतोः ध्रुवपाये पादानमिति सूत्रेणैव त्रपादान अपादानसंज्ञा सिद्ध्यति इति हेतोः वारणार्थानामिप्सीयसूत्रं అనావ్యకమే భగవత భాష్యకృత ఇదం సూత్రం ప్రత్యాఖ్యాతం ఏం స్థితి అగదీశతర్కాలంకారా పూర్వముక్తం శబ్దశక్తి అభిప్రయంతి కూపాదంధం వారయతి అంధనిష్ట కూపకర్మక పతనానుకూల వ్యాపారాభావానుకూలో వ్యాపార

ಶಬ್ದಶಕ್ತಿ ಪ್ರಕಿಕಾರ ಜಗದೀಶತರ್ಕಾಲಂಕಾರ ಕೂಪದ್ದಂ ವಾರೆ ಸೂತ್ರ ಉದಾಹರಣೆಯ ಕೂಪದ್ದಂ ವಾರೆೀ ಪ್ರದರ್ಶ್ಯ ಪ್ರಯೋಗ ಪ್ರದರ್ಶ್ಯ ತೈಯಕರಾ ಮತ ನಿರಾಕರ್ ಉದ್ಯುಕ್ತು ಪ್ರಕೃತಸೂತ್ರ ಪ್ರಖ್ಯನಪರ ಭಾಷ್ಯ ಪ್ರಾಮಣ್ಯನ ತಯ ನೆ

वैयाकरणानुमतम् तुच्छम् इति कथनं जगदीशतत्कालङ्काराणाम् न युज्यते इति नागेशोपाध्यायः अभिप्रैति एवं स्थिते तत्र व्युत्पत्तिवादकाराः यत्र चैत्रादेः नान्तरीयकतया विषभोजनादिकम् प्रसक्तं न तु स्वेच्छातः तत्र चैत्रं विषात् वारयति इति न ಕಿಂತು ಚೈತ್ರ ಸವಿಷನ್ನರೆಯ ಪ್ರಯೋಗ ಕರ್ತವ್ಯ ಗದಾಧರ ಭಟ್ಚಾರ್ಯ ಪ್ರಕೃತೂತ್ರವ್ಯಾಖ್ಯವಸರ ಲಿಖಂದೂಪತಿ ಇದೀನಾ ಉದಾಹರಣೆ ವಿಷಯ ತೈ ಬಹು ನೋಕ್ ವಿಷಾ ವಾರಯತಿ यत्र चैत्रादेः नान्तरिकतया विषभोजनादिकं प्रसक्तं नाम अन्येन सह विषभोजनं नान्तरिकम् अविनाभावि न ना तु स्वेच्छातः तत्र चैत्रं विषाद्वारयति इति प्रयोगः न भवति किन्तु वाक्यं कीदृशं भवति चैत्रं सविषान्नाद्वारयति इत्येव वक्तव्यं केवलं विषा द्वारयति इति न इति ते वदन्ति అధానం విషస్ విషత్వ ఇచ్చా విషయవాే భక్ష్య ఇచ్ఛా విషయత్వం అత విషా వారయతితి ప్రయోగవేషోపాధ్యాయ వర్ణయంతి ఏ అనయరుభయమధ్యే కేదే గదాధరచార్యాం నాగేశోపాధ్యాయ మధ్యే కేదే विषा इति प्रयोगः न किन्तु सविषान्ना द्वारयति इति प्रयोगः भवति इति भट्टाचार्यः वदन्ति उपाध्यायाः किं वदन्ति अवश्यं विषस्य विषत्वेन इच्छाविषयत्व अभावेऽपि भक्ष्यत्वेन इच्छाविषयत्वम् अस्तीति हेतोः विषा इति प्रयोगः इष्ट एव इति नागेशोपाध्यायाः आशीरते अनया रीत अस्ठे विचारिता अंशा एवं सी प्रस्तावनायाम अतीत पाठ उपोद्घाते अंशा उपोदघाते एक सूत्र संबद्धा विचारा तदन लघु व्याख्यानम नाम वारणार्थानाम् इति शब्दस्य कः अर्थः ईप्स् इति शब्दस्य कः अर्थः इत्येवं रीत्या उदाहरणसमन्वयः इत्यादिकं लघुव्याख्याने कृतं ततः नागेशोपाध्यायरीत्या अर्थविचारः तदवसरे कूपादन्धं वारयति यवेभ्यो गां वारयति इत्यादिषु व्रूञ्धातुः यः श्रूयते तदर्थः कः इति विचारः

इति प्रदर्शनं ततः पाठस्य सारः इत्येवम् एते अंशाः अस्मिन् पाठे विस्तरेण विचारिताः इति शम्